ॐ नमो भगवते वासुदेवाय। राजोवाच मन्वन्तरेषु भगवन्यथा मन्वादयस्त्विमे यस्मिन् कर्मणि ये येन नियुक्तास्तद्वदस्व मे। ऋषिरुवाच मनवो मनुपुत्राश्च मुनयश्च महीपते इन्द्राः सुरगणाश्चैव सर्वे पुरुषशासनाः यज्ञादयो याः कथिताः पौरुष्यस्तनवो नृप मन्वादयो जगद्यात्रान्नयन्त्याभिप्रचोदिताः चतुर्युगान्ते कालेन ग्रस्तान् श्रुतिगणान्यथा तपसा ऋषयो पश्यन्यतो धर्मः सनातनः ततो धर्मं चतुष्पादं मनवो हरिणोदिताः युक्ताः सञ्चारयन्त्यद्धा स्वे स्वे काले महीनृप पालयन्ति प्रजापाला यावदन्तं विभागशः यज्ञभागभुजो देवा ये च तत्रान्विताश्च तैः इन्द्रो भगवता दत्तान् त्रैलोक्यश्रियमोर्जिता भुञ्जानः पाति लोकां स्त्रीन् कामं लोके प्रवर्षति ज्ञानं चानुयुगं ब्रूते हरिः सिद्धस्वरूपधृक् ऋषिरूपधरः कर्मयोगं योगेशरूपधृक् सर्गं प्रजेशरूपेण दस्यून्हन्यात् स्वराड्वपुः कालरूपेण सर्वेषामभावाय पृथग्गुणः स्तूयमानो जनैरेभिर्मायया नामरूपया विमोहितात्मभिर्नानादर्शनैर्न च दृश्यते एतत्कल्पविकल्पस्य प्रमाणं परिकीर्तितं यत्र मन्वन्तराण्याहुश्चतुर्दश पुराविदः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामष्टमस्कन्धे चतुर्दशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।